오! <목소리나> विश्वं विष्णुर्व षट्कारो भूतभव्य भवत्प्रभुः भूतात्मा भूतभावनः भूत भूत भूतात्मा परमात्मा च भुप्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदानेता प्रधानः पुरुषेश्वरः नारसिंहव पुष्मान् केशवः पुरुषोत्तमः सर्वश्चर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूश्चम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषीकेशः पद्मनाभो विश्वकर्मा मनुस्पष्टा सविष्टः सविरो ध्रुवः अग्रा शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतश्रिकुब्धामौ पवित्रम् मङ्गलम् परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्शः कृत सुरेशर विश्वरेता प्रजाव अह संवत्सरोदर्शन अजसर्वे सिद्ध सिद्धिस्तवारच्युता वुशा कपियाग व्यस्रुता वसुर्सुमन सत्य साम सं अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुषि रामभ्रुर्विश्वो यो निश्चुचिश्रवः अमृत शाश्वतस्थाणुर्वरारो हो महा जनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेद कविः लोकाध्यक्षुराध्यक्षो धर्माध्यक्षस्तुताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्टश्चतुर्भुजः राजिष्णुर्भोजगम् भोक्ता सहिष्णुर्जगदादिजः अनघो विजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोगश्चुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्वो ध्रूतात्मा नियमो यमः वेद्यो वैद्यस्तदा योगी वीराः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्मी महाशक्तिर्म्युति महा महा अतिर्देश वपु श्रीमा अमे आमा महाद्री धृक महेश्वासो मही भर्ता अनिरुद्ध सुरानंदो गोविंदो गोविंदंति मरीचीर्द मनोह सुपर्णो भुजगोत्तम हिण्यनाभ स्थुतप पद्मनाभ प्रजापति अमृत्युः सर्वद्रुक्सीहस् सद्धाता सन्धिमान स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत धाम सत्यः सत्यपराक्रमः निमिषो निमिष स्रद्वि वाचस्पतिरुदारधिः अग्रणिर्ग्रामिणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रमान् आवर्तरो दिवृन्तात्मा संवृत्तः सम्प्रमर्दनः महस्संवर्ण को वह्निर् अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वजृग्विश्व भुग् विभुः सकर्ता सत्कृतः साधुर्जहुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थः सिद्ध सङ्कल्पः सिद्धिनः सिद्धि वृषा हि वृष भो वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसादरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः दैकरूपो बृहद्रूपश्चिपि प्रकाशरः ओजस्तेजो प्रकाशात्मा ओजस्ते प्रकाशा प्रतापरः वृद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कर द्युतिः अमृतांशुद्भवो भानुश्चशिबिन्दुः सुरेश्वरः औषधम् जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो यो अदृश्यो व्यक्तूप्च सहस्रजिदन तिदीषो विशिष सृष्टे शिखंडी नहुशोश क्रोधा क्रोध कृत्कर्ता विश्वबाहीधर अच्छु प्रथि प्राण प्राण दो वाज अतिधिधिष्ठ रगत प्रतिष्ठि स्कंद धूर्यो वरद वायुवाहन वासुदेव बृहद्भादिदेव पुरंदर अशोक स्तारणस्ता शूर शौरीर्जनेशर अुकुश्चावर् पद्मी पद्मीभेण पद्मनाभोर विन्दाक्ष पद्मत महर्दिर् ऋद्धो वृद्धात्मा महाक्षो गुड़ध्वज अतु भो समयन्यो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीबा समिति वीक्षरोहितो मार्गो हेतुर्दामोदरः सह महिधरो महाभावो वेगवानमिताशनः बुद्धवक्षो भटो देवः शीधर्वः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानस्थानस्थानदोधुवः परिधिः परमम् स्पष्टः शुभे क्षणः रामो विरा यो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः ऋतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो भूर्धर्म यूपो महामखः नक्षत्र दे निर्नक्षत्री क्षमः क्षामः समीहरः यज्ञयिज्ञो महेजश्च क्रतुः सत्रम् सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सूक्ष्म सुघोष सुखद सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदाणः स्वापनः स्वपशोऽव्यापि नैकान्मा नैकर्म कृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्म गुब्धर्वी अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो ज्ञानगम्य पुरातन शरीरभूतभृभोक्ता कपिन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः सत्तमः विनयोजयः सत्यसन्धो नासारः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मीत विक्रमः अम्भोनिधिर हन्तात्मा महोदतिशयोत्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मे नीपतिः त्रिपदस्त्रि दशाध्यक्षो महाशृङ्गः कृतात्तकृत् महावराहो गोवित्तः सुषेणः कनकाकदी कुहो गभीरो गहनो गुप्तश्चक्र गदाधरः वेरः स्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्पराक्षो महामनः भगवान्भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिः सत्तमः सुधन्वाखण्ड परशुर्तारुणो द्रविणप्रदः दिवस्पृक् सर्वदृक्व्यासो वाचस्पतिर्योनिजः त्रीसामासाम गत् साम निर्वाणम् भेषजम् भिषम् सन्न्यासकृच्छ मह शान्तौ निष्ठा शान्तीपरायणम् शुभाङ्गशान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गुप्ता वृषभाक्षो वृष अनिवर्ती अवर्तीवृत्ता संक्षिप्ता क्षेम कृषि श्रीवत्सवास श्रीपति श्रीमतांबर श्रीध श्रीश्रीनिवास श्रीनिधिश्री विभान श्रीधर श्रीक्रेय श्रीमा लोकत्रयाश्रय स्वक्षशतानंदो विजितात्मा विजिता सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतश्चक्षुर्नीशः शाश्वतः स्थिरः ऊषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मीतविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहारहरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेज महोरग महा क्रतुर्माहाय्ज्वा महायज्ञो महा हतव्य स्तव प्रियंतुति प्रिय पूर्ण पूयिता पुण्य पुण्यकर्तिरना मनोज वस्तीको वसुरेता वसुप्रद वसुदो वासुदेव वसुर्वसुमनाहवति सत्ति सत्ता सद्भुति सत्रायण शूरसेनो युश्रेष्ठ सन्निवासः सुनः भूता वासु वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिव्यक्तः शतमूर्तिः शतानः एको नैकः सवः कः किं यत् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो हे वराङ्गश्चन्दनाङ्गदी वीराः विषमः शून्यो धृताशीरचलश्चलः अमानी त्रिलोकधृक् सुमेधामेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर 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 चतुर्भावश्चतुर्वेद समावर्तो ृत्तात्मा दुर्जयो दुरति दुर्लभो दुर्गमो दुर्गो, दुर्गो दुराभासो दुरारिः शुभाङ्गो लोकसारङ्गः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः सुन्दो रत्ननाभः सुलोचनः अर्को वाचस शृङ्गी जयन्तः सर्वविद्ययी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुद्धो महाकर्तो महाभूतो महानिधिः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुजिच्छत्रुतापरः न्यग्रोधो दुम्बरोष्वच्छः सहस्रार्चिः सप्त जिंवः सप्तैरः सप्तवाहनः अमूर्तिरनघो चिन्त्यौ भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलौ गुणभ्रू निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग् वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामरः आश्रमः श्रमण क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता अपराजितः सर्वसौ नियत्ता नियमो यम सत्वांसात्त्क सत्य सत्य धर्मरायण अभिप्रा प्रिया प्रियति वर्धन विहाय सदतिर्ज्योतिचिर्हुत भुग् विभु रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुक् सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मर्षी लोकाधिष्ठानमद्भुतः सनात्सनात्तनतमः कपिलः कपिरव्ययः स्वस्तिरः रः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमव्यूर्जितशासनः शब्दातिदः शब्दसहः शशिरः शर्वरीकरः अक्रुरः पेशलो दक्षो। दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनंतूपो नीर्जीतुर्भया मह चतुरश्रोग भीरात्मा विदिशो व्यादिशो दिश अनादिभुर्भुवो लक्ष्मी सुवीरो ऋचिरांगद जन जन जन्मा भीम पराक्रम अधार निलो धाता पुष्पहास ऊर्ध्वग ऊर्ध सचाराणद प्रणव प्रमाण प्राणनील प्राणभृत्ण जीवन तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरादिदः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञ कृद्यज्ञि यज्ञभृ यज्ञसाधनः एव च द्यकृद्य। आत्मयो निस्वय जातो वैखान साम देवकी देवी नंदन स्रष्टा क्षिश पापनाशन शंख बृंदक चक्री शारद सर्व रथांगक्षोभ्य प्रहरणयुर्वरणयुध ओम नमती वनमालिगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालिगदीशाङ्गी शङ्खी वनमालि चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालिगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति